కడప జిల్లా బద్వేల్లో తెలుగుదేశం పార్టీ సీనియర్ నాయకులు డాక్టర్ కొంకుల రాంబాబు సతీమణి విజయకుమారి దంపతుల ఆధ్వర్యంలో వారి స్వగృహం నందు కార్తీక పౌర్ణమి సందర్భంగా సత్యనారాయణ వ్రతాన్ని నిర్వహించారు. ఈ వ్రతానికి స్థానిక మహిళలు హాజరై భక్తి శ్రద్ధలతో పూజా కార్యక్రమంలో పాల్గొన్నారు. ఈ సందర్భంగా డాక్టర్ కొంకుల రాంబాబు దంపతులు మాట్లాడుతూ నియోజకవర్గంలోని ప్రజలు వారి కుటుంబీకులు సుఖశాంతులతో వర్ధిల్లాలని వ్రతాన్ని ఆచరిస్తున్నట్లు వారు తెలిపారు. అనంతరం వ్రతంలో పాల్గొన్న మహిళలకు రాంబాబు విజయకుమారి దంపతుల చేతుల మీదుగా పూజారులు తీర్థ ప్రసాదాలను అందజేసి అందరినీ ఆశీర్వదించారు. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। मधुना स्तपयामि। स्वादुपवस्त दिव्याय जन्मने स्वादुरिन्द्राय स्वहवेतुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मदमागुं अदाभ्यः ईशानां सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। शर्करया स्नपयामि। ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। शर्करया स्नपयामि। या पर्णेर्या भरा पुष्पायाश्च पुष्पणीः बृहस्पति प्रचोदयात्तानो मुञ्जन् स्वगुंहसः फलोदकेनास्नपयामि। अगोहिष्ठामयो भवः स्थानमूर्जे दधातन माहेरणाय चक्षते योगस्य पदमोरसः तस्य बाधे देहनः उषधीरवमादरः तस्मारङ्गमामभो यस्य क्षयाय।